विष्णोदयाशसेवावर्धन्तु भाङ्गिरः जुम्नैर्वाजे विनायकम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे वामश्च मे ज्ञानश्च मे सुश्च मे निःपञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे चक्षुश्च मे बलञ्च महोजश्च मे सहश्च महायुश्च मे जरा च आत्मा च मे तनोश्च मे सम्मद मे ब्रह्मच मे ज्ञानि च मे शानि च मे भरोरुंसि च मे शरीराणि च मे ज्येष्ठञ्च महाधिपत्यञ्च मे मन्युश्च मे भावश्च मे वश्च मे म्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे अश्वा च मे द्राभिया च मे बुद्धं च मे बुद्धिश्च मे वित्तं च मे श्रद्धा च मे जगच्च मे धनं च